पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुला कथं वा पाणिभ्याम् उपयमनकाले पुरभिधा यदा दायन्यस्तौ दृशति दयमानेन मनसा पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुला कथं वा पाणिभ्याम् उपयमनकाले पुरभिधा यदा दायन्यस्तौ दृशति दयमानेन मनसा पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुला कथं वा पाणिभ्याम् उपयमनकाले पुरभिधा यदा दायन्यस्तौ दृशति दयमानेन मनसा पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुला कथं वा पाणिभ्याम् उपयमनकाले पुरभिधा यदा दायन्यस्तौ दृशति दयमानेन मनसा पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुला कथं वा पाणिभ्याम् उपयमनकाले पुरभिधा यदा दायन्यस्तौ दृशति दयमानेन मनसा पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुला कथं वा पाणिभ्याम् उपयमनकाले पुरभिधा यदा दायन्यस्तौ दृशति दयमानेन मनसा पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुला कथं वा पाणिभ्याम् उपयमनकाले पुरभिधा यदा दायन्यस्तौ दृशति दयमानेन मनसा पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुला कथं वा पाणिभ्याम् उपयमनकाले पुरभिधा यदा दायन्यस्तौ दृशति दयमानेन मनसा
पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुला कथं वा पाणिभ्याम् उपयमनकाले पुरभिदा यदा दायन्यस्तं दृशति दयमानेन मनसा पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुला कथं वा पाणिभ्याम् उपयमनकाले पुरभिदा यदा दायन्यस्तं दृशति दयमानेन मनसा पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुला कथं वा पाणिभ्याम् उपयमनकाले पुरभिदा यदा दायन्यस्तं दृशति दयमानेन मनसा पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुला कथं वा पाणिभ्याम् उपयमनकाले पुरभिदा यदा दायन्यस्तं दृशति दयमानेन मनसा पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुला कथं वा पाणिभ्याम् उपयमनकाले पुरभिदा यदा दायन्यस्तं दृशति दयमानेन मनसा पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुला कथं वा पाणिभ्याम् उपयमनकाले पुरभिदा यदा दायन्यस्तं दृशति दयमानेन मनसा पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुला कथं वा पाणिभ्याम् उपयमनकाले पुरभिदा यदा दायन्यस्तं दृशति दयमानेन मनसा पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुला कथं वा पाणिभ्याम् उपयमनकाले पुरभिदा यदा दायन्यस्तं दृशति दयमानेन मनसा पदं ते
पदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुला कथं वा पाणिभ्याम् उपयमनकाले पुरभिदा यदा दायन्यस्तं दृशदि दयमानेन मनसा